पञ्चमुखी हनुमान कवचम् विनियोगः। ॐ अस्य श्री पञ्चमुख हनुमान मन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्री पञ्चमुख विराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्तिः, क्रां कीलकं, क्रों कवचं, क्रैं अस्त्राय फट्। मम सकल कार्यार्थं सिद्ध्यर्थे जपे विनियोगः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि, शृणु सर्वाङ्गे सुन्दरं यत्कृतं देवदेवेशे ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनम्। पश्चिमे गारुणं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलों। भिन्दिपालं ज्ञानमुद्रां दसर्वे मुनिपुङ्गवा एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखं। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकविमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप् छन्दः, श्री सीतारामचन्द्रो देवता, हनुमानति बीजं, वायुदेवता इति शक्तिः, श्रीरामचन्द्रावर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ हं हनुमान अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनी सुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरे दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्त समुद्रान्तराल लङ्घिताय। पिङ्गलनयनामित विक्रमाय सूर्यबिम्बफलसेवाधिष्ठित पराक्रमाय सञ्जीवन्य अङ्गद लक्ष्मण महाकपिसैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सह रामचन्द्रवर प्रसादाय षड्प्रयोगागम पञ्चमुखे हनुमन मन्त्र जपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीर हनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याप्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठेन्नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं, पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं, षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं, सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं, नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं, दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गे सुन्दरं यत्कृतं देवदेवेशे ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनम्। पश्चिमे गारुणं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरम्। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलोम्। भिन्दिपालं ज्ञानमुद्रां दसर्वे मुनिपुङ्गव। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकविमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप् छन्दः, श्री सीतारामचन्द्रो देवता, हनुमानति बीजं, वायुदेवता इति शक्तिः। श्रीरामचन्द्रावर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ हं हनुमान अंगुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अंजनी सुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरे दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्तसमुद्रान्तराल लङ्घिताय पिङ्गलनयनामित विक्रमाय सूर्यबिम्बफल सेवाधिष्ठित पराक्रमाय सञ्जीवन्य अंगद लक्ष्मण महाकपिसैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सह रामचन्द्रवर प्रसादाय षट् प्रयोगागम पञ्चमुखे हनुमन मंत्र जपे विनियोगः। ॐ ह्रीं हरिमर्कट मर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीर हनुमते पर्यन्त्र तन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखे वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखे हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखे हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याप्रथमब्रह्माण्डनायकाय पञ्चमुखे हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखे हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठेन्नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं, पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं, षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं, सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं, नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं, दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गे सुन्दरं यत्कृतं देवदेवेशे ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनम्। पश्चिमे गारुणं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दसर्वे मुनिपुङ्गवा एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकविमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप् छन्दः, श्री सीतारामचन्द्रो देवता, हनुमानति बीजं, वायुदेवता इति शक्तिः। श्रीरामचन्द्रावर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ हं हनुमान। अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनीसुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनामित विक्रमाय सूर्यबिम्बफलसेवाधिष्ठित पराक्रमाय सञ्जीवन्य अङ्गदलक्ष्मण महाकपिसैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सह रामचन्द्रवर प्रसादाय षट्प्रयोगागम पञ्चमुखे हनुमन् मन्त्र जपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखे वीर हनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखे हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखे हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखे वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखे हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखे हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याप्रथमब्रह्माण्डनायकाय पञ्चमुखे हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखे हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठेन्नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं, पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं, षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं, सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं, नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं, दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गे सुन्दरं यत्कृतं देवदेवेशे ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजो वपुषा भीषणं भयनाशनम्। पश्चिमे गारुणं वक्त्रं वक्रतुण्डमहाबलम्। सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं कृष्णदीप्तभूमपम्। पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरम्। दुर्गते शरणं तस्य सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम्। मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलोम्। भिन्दिपालं ज्ञानमुद्रां दसर्वे मुनिपुङ्गवा। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं। शत्रुसंहर मां रक्ष श्रियदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप् छन्दः, श्री सीतारामचन्द्रो देवता, हनुमानति बीजं, वायुदेवता इति शक्तिः। श्रीरामचन्द्रावर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ हं हनुमान अंगुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अंजनी सुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्त समुद्रान्तराल लङ्घिताय पिङ्गल नयनामित विक्रमाय सूर्यबिम्ब फल सेवाधिष्ठित पराक्रमाय सञ्जीवन्या अंगद लक्ष्मण महाकपि सैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सह रामचंद्रवर प्रसादाय षट् प्रयोगागम पंचमुखे हनुमन मंत्र जपे विनियोगः। ॐ ह्रीं हरिमर्कट मर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कट मर्कटाय डं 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 आकर्षणाय सकल संपत्कराय। पञ्चमुखी वीर हनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय राम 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याप्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठेन्नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं, पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं, षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं, सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं, नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं, दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गे सुन्दरं यत्कृतं देवदेवेशे ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनम्। पश्चिमे गारुणं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरम्। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलों। भिन्दिपालं ज्ञानमुद्रां दसर्वे मुनिपुङ्गव एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकविमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप् छन्दः, श्री सीतारामचन्द्रो देवता, हनुमानति बीजं, वायुदेवता इति शक्तिः, श्रीरामचन्द्रावर प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः। ॐ हं हनुमान अंगुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अंजनी सुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्त समुद्रान्तराल लङ्घिताय पिङ्गलनयनामित विक्रमाय सूर्यबिम्बफल सेवाधिष्ठित पराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकपिसैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सह रामचन्द्रवर प्रसादाय षट् प्रयोगागम पञ्चमुखे हनुमन मन्त्र जपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीर हनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्या प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठेन्नित्यं सर्वसम्पत्करं परम्। चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरम्। पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणम्। षड्वारं तु पठेन्नित्यं सर्वदेववशीकरम्। सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम्। अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकम्। दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। श्रीपञ्चमुखे हनुमत्कवचं श्रीहनुमतार्पणमस्तु। ॐ श्री हनुमते नमः। ॐ श्री पञ्चमुखे वीर हनुमते नमः।